भाषा शिक्षण में आपका हार्दिक स्वागत है। पूर्व पाठ में हमने वर्णवाचक शब्दों के बारे में विशेष जानकारी प्राप्त की थी। इस बार पहले हम उनके बारे में अभ्यास करेंगे और फिर नूतन शब्दों का अभ्यास करेंगे। नमो नमः। नमो नमः। संस्कृत भाषा शिक्षणे भवतां हार्दं स्वागतम्। सज्जाः भवन्तु। वयं संस्कृत संभाषणस्य अभ्यासं कुर्मः। पूर्वतनपाठे वयं वर्णानां परिचयं प्राप्तवन्तः। इदानीं तस्य एव अधिकम् अभ्यासं कुर्मः। पुष्पं। पुष्पस्य वर्णः रक्तः। पुष्पस्य वर्णः कः? पुष्पस्य वर्णः रक्तः। कन्दुकस्य वर्णः कः? कन्दुकस्य वर्णः रक्तः। पर्णं। पर्णस्य वर्णः हरितः। पर्णस्य वर्णः कः? पर्णस्य वर्णः हरितः। शुकः। शुकस्य वर्णः कः? शुकस्य वर्णः हरितः। धनस्यूतः। धनस्यूतस्य वर्णः कृष्णः। धनस्यूतस्य वर्णः कः? धनस्यूतस्य वर्णः कृष्णः। काकः। काकस्य वर्णः कृष्णः। काकस्य वर्णः कः? काकस्य वर्णः कृष्णः। पत्रं। पत्रस्य वर्णः कः? पत्रस्य वर्णः श्वेतः। सुधाखण्डः। सुधाखण्डस्य वर्णः कः? सुधाखण्डस्य वर्णः श्वेतः। कार्यानं। कार्यानं। कार्यानस्य वर्णः पीतः। कार्यानस्य वर्णः पीतः। कार्यानस्य वर्णः कः? कार्यानस्य वर्णः पीतः। सञ्चिका। सञ्चिकायाः वर्णः कः? सञ्चिकायाः वर्णः पीतः। पुष्पस्य वर्णः कः? पुष्पस्य वर्णः पीतः। ध्वजः। ध्वजे के वर्णाः सन्ति? हरितः, श्वेतः, काषायः। ध्वजे के वर्णाः सन्ति? ध्वजे हरितः, श्वेतः, काषायः। उत्तमम्। केशः। केशस्य वर्णः कः? केशस्य वर्णः कृष्णः। भवत्याः शाटिकायाः वर्णः कः? मम शाटिकायाः वर्णः नीलः। भवत्याः शाटिकायाः वर्णः कः? मम शाटिकायाः वर्णः कृष्णः। उत्तमम्। तस्याः शाटिकायाः वर्णः कः? एतस्याः शाटिकायाः वर्णः हरितः। भवत्याः शाटिकायाः वर्णः कः? मम शाटिकायाः वर्णः रक्तः। आकाशस्य वर्णः कः? आकाशस्य वर्णः नीलः। एवं वर्णाः सन्ति। प्रधानतया एते वर्णाः कृष्णः, नीलः, नीलः, पीतः, पीतः, श्वेतः, श्वेतः, रक्तः, हरितः, काषायः। काषायः। अब आप एक दृश्य देखेंगे और एक गीत सुनेंगे जिसमें वर्णवाचक शब्दों का प्रयोग किया गया है। श्वेतः, श्वेतः, हंसः, श्वेतः, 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 दन्तः, श्वेतः, कृष्णः, कृष्णः, काकः, कृष्णः, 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 केशः, कृष्णः, नीलः, नीलः, मेघः, नीलः, नीलः, नीलः,
वयं पूर्वतनपाठे ईदृश तादृश कीदृश इत्येतेषां शब्दानाम् अभ्यासं कृतवन्तः। इदानीं तस्यैव अधिकम् अभ्यासं कुर्मः। मम समीपे ईदृशपुस्तकम् अस्ति। भवत्याः समीपे ईदृशपुस्तकम् अस्ति वा? मम समीपे तादृशपुस्तकं नास्ति। मम समीपे ईदृश पाञ्चालिका अस्ति। भवत्याः समीपे ईदृश पाञ्चालिका अस्ति वा? तादृशपाञ्चालिका नास्ति। मम समीपे ईदृश क्रीडनकम् अस्ति। भवत्याः समीपे ईदृश क्रीडनकम् अस्ति वा? मम समीपे तादृशक्रीडानकम् अस्ति। मम गृहे ईदृश पुष्पम् अस्ति। भवत्याः गृहे ईदृश पुष्पम् अस्ति वा? मम गृहे तादृशपुष्पम् अस्ति। मम समीपे ईदृश क्रीडनकम् अस्ति। भवतः समीपे ईदृश क्रीडनकम् अस्ति वा? मम समीपे तादृशक्रीडनकं नास्ति। उपविशतु। भवतः समीपे ईदृश कङ्कतम् अस्ति वा? मम समीपे तादृशकङ्कतम् अस्ति। उत्तमम्। उपविशतु। भवतः गृहे ईदृश आसन्दः अस्ति वा? मम गृहे तादृश आसन्दः अस्ति। इदानीम् ईदृश तादृश कीदृश इत्येतेषाम् उपयोगं कृत्वा वाक्यानि वदन्तु। के वदन्ति? भवती वदतु। भवती ईदृशवस्त्रं न धरति वा? आम्, अहं तादृशवस्त्रं धरामि। भवती वदतु। भवती ईदृशतिलकं न इच्छति वा? न, अहं तादृशतिलकं न इच्छामि। उपविशतु। भवती वदतु। भवत्याः समीपे ईदृशवनितास्यूतः अस्ति वा? मम समीपे तादृशवनितास्यूतः अस्ति। इदानीं भवन्तः वदन्तु। भवत्याः समीपे ईदृश उपनेत्रम् अस्ति वा? न, मम समीपे तादृश उपनेत्रं नास्ति। उपविशतु। वदतु। भवत्याः समीपे ईदृशम् अङ्गुलीयकम् अस्ति वा? न, मम समीपे तादृश अङ्गुलीयकं नास्ति। उपविशतु। भवान् वदतु। भवत्याः समीपे ईदृशघटी अस्ति वा? न, मम समीपे तादृश घटी नास्ति। भवान् वदतु। भवत्याः समीपे ईदृशपुस्तकम् अस्ति वा न वा? आम्, मम समीपे तादृश पुस्तकम् अस्ति। उपविशतु। लेखनी अस्ति किन्तु न लिखति। धनस्यूतः अस्ति। धनस्यूतः अस्ति किन्तु धनं नास्ति। उपनेत्रम् अस्ति किन्तु न धरामि। वाहनस्य कुञ्चिका अस्ति किन्तु न ददामि। लेखनी अस्ति किन्तु न लिखति। वाहनस्य कुञ्चिका अस्ति किन्तु न ददामि। इदानीम् अहं वाक्यद्वयं वदामि। भवन्तः किन्तु योजयित्वा पुनः वदन्तु। यथा विद्युत् अस्ति दूरदर्शनं कार्यं न करोति। विद्युत् अस्ति किन्तु दूरदर्शनं कार्यं न करोति। पिपासा अस्ति सः जलं न पिबति। पिपासा अस्ति किन्तु सः जलं न पिबति। धनिकस्य समीपे बहु धनम् अस्ति, दानं न करोति। धनिकस्य समीपे बहु धनम् अस्ति किन्तु दानं न करोति। तस्य बुभुक्षा अस्ति
भोजनं न करोति तस्य बुभुक्षा अस्ति किन्तु भोजनं न करोति तस्याः शिरोवेदना अस्ति गुलिकां न स्वीकरोति तस्याः शिरोवेदना अस्ति किन्तु गुलिकां न स्वीकरोति शिरः अस्ति बुद्धिः नास्ति शिरः अस्ति किन्तु बुद्धिः नास्ति इदानीं भवन्तः किन्तु उपयोगं कृत्वा वाक्यानि वदन्तु वदतु मम समीपे हस्तघटी अस्ति किन्तु कार्यं न करोति उत्तमम् उपविशतु वदतु मम समीपे लेखनी वर्तते किन्तु न अहं लिखामि भवान् वदतु मम समीपे उपनेत्रम् अस्ति किन्तु अहं द्रष्टुं न शक्नोमि उपविशतु भवान् वदतु मम समीपे कर्णकुण्डलम् अस्ति किन्तु न धरामि उत्तमम् उपविशतु वदतु मम इदानीं पिपासा भवति किन्तु न पिबामि उत्तमम् भवान् वदतु मम गृहे दूरदर्शनम् अस्ति किन्तु अहं न पश्यामि भवान् वदतु मम समीपे यानम् अस्ति किन्तु न चलति उत्तमम् भवान् वदतु संस्कृतम् अतिसरलं वर्तते किन्तु सर्वे जनाः न वदन्ति उत्तमं भवती वदतु अहं दानं कर्तुम् इच्छामि किन्तु धनं नास्ति उत्तमं भवती वदतु अत्र कृष्णफलकम् अस्ति किन्तु मम गृहे नास्ति उत्तमं भवती वदतु मम पुत्री बुद्धिमती अस्ति किन्तु सम्यक् अध्ययनं न करोति उत्तमम् उपविशतु भवती वदतु मम गृहे धनम् अस्ति किन्तु न भवति अस्माकं देशे जनसंख्या अधिका अस्ति किन्तु साक्षरता न्यूना अस्ति सर्वदा अहं वाक्यं वदामि किन्तु अद्य न वदामि संस्कृतमेव सम्भाषणं कर्तुम् इच्छामि किन्तु न शक्नोमि लेकिन इस अर्थ में किंतु अव्यय का प्रयोग किया जाता है। पुस्तकं पुस्तकं बृहत् अस्ति पुस्तकं लघु अस्ति पुस्तकं लघु अस्ति यानं बृहत् अस्ति यानं लघु अस्ति यानं कथम् अस्ति यानं लघु अस्ति पर्णं बृहत् अस्ति पर्णं बृहत् अस्ति पर्णं लघु अस्ति पर्णं कथम् अस्ति पर्णं बृहत् अस्ति भावचित्रं कथम् अस्ति भावचित्रं बृहत् अस्ति भावचित्रं कथम् अस्ति भावचित्रं लघु अस्ति कन्दुकं कथम् अस्ति कन्दुकं बृहत् अस्ति कन्दुकं कथम् अस्ति कन्दुकं लघु अस्ति पात्रं बृहत् अस्ति वा लघु अस्ति वा पात्रं बृहत् अस्ति पात्रं कथम् अस्ति पात्रं लघु अस्ति उत्तमम् बेङ्गळूरुनगरं बृहत् अस्ति विधानसौधं बृहत् अस्ति मम गृहं लघु अस्ति कल्कत्तानगरं बृहत् अस्ति सूरत् नगरं लघु अस्ति इदानीं भवन्तः लघु बृहत् उपयोगं कृत्वा वाक्यानि रचयन्तु वदतु अक्षरभवनं बृहत् अस्ति मम गृहं लघु अस्ति भवन्तः वदन्तु महाभारतं बृहत् अस्ति मम मुखं लघु अस्ति भारतस्य सेना अत्यन्तं बृहत् अस्ति क्रीडाङ्गणं बृहत् अस्ति मम शिखा बृहत् अस्ति अस्य शिखा लघु अस्ति उत्तमम् विद्यापीठं बृहत् अस्ति अस्य शरीरं बृहत् अस्ति
गजस्य शरीरं बृहत् अस्ति। अम्बा मम रोटिका मास्तु। एकां खादतु, चिन्ता नैव। जलं ददातु। स्वीकरोतु। व्यञ्जनं परिवेशयामि। अम्बा व्यञ्जनं कटुः अस्ति। एतत् खादतु। गृञ्जनकस्य व्यञ्जनं कटुः नास्ति। खादन्तु, सावधानेन खादन्तु। भवती अपि खादतु। न, अनन्तरं खादामि। अस्तु। अम्बा किञ्चित् व्यञ्जनं परिवेशयतु। स्वीकरोतु। अंकितः मन्दं मन्दं खादतु। ओदनं परिवेशयामि। सारं परिवेशयामि वा? मम सारं परिवेशयतु। मम अपि सारः। लवणं परिवेशयामि वा? किञ्चित् परिवेशयतु। स्वीकरोतु। किञ्चित् अवलेहं परिवेशयतु। स्वीकरोतु। मह्यमपि परिवेशयतु। अद्य मिष्टान्नमपि अस्ति। स्वीकरोतु। एकं पर्याप्तं। भवानपि स्वीकरोतु। अस्तु। सावधानेन खादतु। मन्दं मन्दं खादतु आंटी। न पातयतु। तक्रम् आवश्यकं वा? मास्तु। किञ्चित् चषके ददामि, पिबतु। मास्तु मास्तु, इदानीं मिष्टान्नं खादितवान् किल, मास्तु। वयम् इदानीम् एकं सुभाषितं शृण्मः। चिन्तनीया हि विपदाम् आदावेव प्रतिक्रिया न कूपखननं युक्तम् प्रदीप्तेवं हि न गृहे चिन्तनीया हि विपदाम् आदावेव प्रतिक्रिया न कूपखननं युक्तम् प्रदीप्तेवं हि न गृहे प्रदीप्तेवं हि न गृहे प्रदीप्तेवं हि न गृहे। सुभाषितस्य अर्थः एवम् अस्ति। विपत्तीनाम् आगमनात् पूर्वमेव प्रतिक्रिया चिन्तनीया, तदनन्तरं चिन्तनेन प्रयोजनं नास्ति। यथा यदा गृहम् अग्निना ज्वलति तदा जलसंग्रहार्थं कूपखननम् उचितं न, पूर्वमेव जलस्य संग्रहः करणीयः, अतः पूर्वमेव चिन्तनीयम्। इसका अर्थ यह है, विपत्ति के आने से पहले प्रतिक्रिया का चिंतन कर लेना चाहिए, क्योंकि घर में आग लग जाने पर कुआं खोदना उचित नहीं है। अहम् इदानीम् एकां कथां वदामि।
भवन्तः सावधानेन शृण्वन्तु। कस्मिंश्चित् अरण्ये कश्चन व्याधः आसीत्। सः प्रतिदिनं मृगयां कृत्वा प्राणिनां मांसं चर्म च विक्रीय जीवनं करोति स्म। एकदा सः अरण्यं गतवान्। तत्र मार्गभ्रष्टः अभवत्। तदा इतस्ततः अटने एव सायंकालः जातः। तदा कश्चन व्याघ्रः अकस्मात् पुरतः आगतः। सः व्याधस्य मार्गम् अवरुद्धवान्। भीतः व्याधः तत्रैव विद्यमानं कञ्चित् वृक्षम् आरूढवान्। वृक्षस्य शाखायां कश्चन भल्लूकः उपविष्टः आसीत्। तं दृष्ट्वा व्याधः कंपितः। तदा भल्लूकः उक्तवान्, भयं मा भवतु, अहं भवतः रक्षणं करोमि इति। तदा व्याधः तत्रैव शाखायाम् उपविष्टवान्। भल्लूकः पुनरपि उक्तवान्, इदानीं भवान् निश्चिन्ततया निद्रां करोतु, अहं रक्षणं करोमि। एकस्य यामस्य अनन्तरम् अहं निद्रां करोमि, भवान् रक्षणं करोतु इति। व्याधः निद्रां कृतवान्। वृक्षस्य अधः व्याघ्रः व्याधस्य प्रतीक्षायाम् एव आसीत्। तदा व्याघ्रः भल्लूकम् उक्तवान्, मित्र, आवां मृगौ, एषः व्याधः अस्माकं वैरी। इदानीं भवान् तस्य रक्षणं करोति चेदपि श्वः सः भवन्तं मारयति। अतः तम् अधः पातयतु इति। तदा भल्लूकः उक्तवान्, भो मित्र, यदि अहं तं मुञ्चामि तर्हि इहलोके अपख्यातिः, परलोके दुर्गतिः च भवेत्। अतः एतं न मुञ्चामि इति उक्तवान्। कश्चन कालः अतीतः। व्याधः जागरितवान्। भल्लूकः निद्रां कृतवान्। तदा व्याघ्रः उक्तवान्, भवतः शत्रु अस्ति भल्लूकः, अतः तस्य जागरणात् पूर्वम् एव तम् अधः पातयतु इति। तदा व्याधः निद्रामग्नं भल्लूकम् अधः पातितवान्। पातनसमये जागरितः भल्लूकः काञ्चित् शाखाम् अवलम्ब्य वृक्षं यथापूर्वम् आरूढवान्। तदा पुनः स्वस्थानं गत्वा उपविष्टवान्। तं दृष्ट्वा व्याधः कंपितः अभवत्। तदा व्याघ्रः भल्लूकम् उक्तवान्, भवान् एतस्य रक्षणं करोति चेदपि भवन्तं मारयितुं सः उद्युक्तः, अतः एतम् अधः पातयतु इति। तदा भल्लूकः समाधानेन उक्तवान्, मित्र, दुर्जनेभ्यः अपकारिभ्यः च विवेकिनः न कुप्येयुः। अपकारिभ्यः उपकारः करणीयः इति नीतिः अस्ति। अतः अहम् एनं न मुञ्चामि इति। बहुधा व्याघ्रेण प्रार्थितः चेदपि भल्लूकः व्याधं प्रभातपर्यन्तं रक्षितवान्। एवं भल्लूकः दुर्जने अपि व्याधे औदार्यं दर्शितवान्। कथायाः अर्थं ज्ञातवन्तः किल? ज्ञातवन्तः। धन्यवादः। नमो नमः।